जय लक्ष्मी माता मैया, जय लक्ष्मी माता। तुम्हें को निश दिन सेवत हरि विष्णु विधाता। ओम जय लक्ष्मी माता। उमा रमा ब्रह्मानी तुम ही जग माता मैया, तुम ही जग माता। सूर्य चंद्रमा ध्यावत नारद ऋषि गाता। ओम जय लक्ष्मी माता। दुर्गा रूप निरंजनी सुख संपत्ति दाता मैया, सुख संपत्ति दाता। जो कोई तुमको ध्याता रिद्धि सिद्धि पाता। ओम जय लक्ष्मी माता। तुम पाताल निवासिनी तुम ही शुभ दाता मैया, तुम ही शुभ दाता। कर्म प्रभाव प्रकाशनी भव निधि की त्राता। ओम जय लक्ष्मी माता। जिस घर में तुम रहती सब सद्गुण आता मैया, सब सद्गुण आता। सब संभव हो जाता मन नहीं घबराता। ओम जय लक्ष्मी माता। तुम बिन यज्ञ न होवे वस्त्र न कोई पाता मैया, वस्त्र न कोई पाता। खान पान का वैभव सब तुमसे आता। ओम जय लक्ष्मी माता। शुभ गुण सुंदर मंदिर शिरु दधी जाता मैया, शिरु दधी जाता। रत्न चतुर्दश तुम बिन कोई नहीं पाता। ओम जय लक्ष्मी माता। महालक्ष्मी जी की आरती जो कोई जन गाता। उरे आनंद अति उपजे पाप उतर जाता। ओम जय लक्ष्मी माता। बोलो भगवती महालक्ष्मी की जय। ओम विष्णु प्रिये नमस्तुभ्यं नमस्तुभ्यं जगद्धृते आर्तिहंत्री नमस्तुभ्यं समृद्धि कुरु मे सदा। नमो नमस्ते महामाये श्रीपीठे सुरपूजिते शंख चक्र गदा हस्ते महालक्ष्मी नमस्तुते। महादेवी महालक्ष्मी नमस्ते त्वं विष्णु प्रिये शक्तिदायी महालक्ष्मी नमस्ते दुख भंजनी शय्य प्राप्ति निमित्त आए महालक्ष्मी नमामि अहं। पतितो उद्धारिणी देवी नमामि अहं पुनः पुनः। वेदास्त्वां संस्तुवन्ति शास्त्राणि च मुहुर्मुहुः देवास्त्वां प्रणमन्ति लक्ष्मी देवी नमस्तुते। नमस्ते महालक्ष्मी नमस्ते भवभञ्जनी भुक्ति मुक्ति न लभ्यते महादेवी त्वयि कृपा विना। त्वयि कृपा विना सुख सौभाग्यं न प्राप्नोति पत्रलक्ष्मी न विधते न तत्फलं समाप्नोति। महालक्ष्मी नमामि अहं देहि सौभाग्यम् आरोग्यं देहि मे परं सुखं रूपं देहि जनम जयं देहि यशो देहि द्वेषो जहि। विदेहि देवी कल्याणं विदेहि परम आश्रयं विद्यावन्तं यशवन्तं लक्ष्मवन्तं जनं कुरु। अचिन्त्यरूपचरिते सर्वशत्रुविनाशिनी नमस्ते तु महामाया सर्वसुखप्रदायिनी। नमामि अहं महालक्ष्मी नमामि अहं सुरेश्वरी नमामि अहं जगद्धात्री नमामि अहं परमेश्वरी। ओम शांताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभांगं लक्ष्मीकान्तं कमलनयनं योगिविध्यानगम्यं वन्दे विष्णुभवहरं सर्वलोकैकनाथं। ओम गण गणपति नमो नमः। ओम उमा महेश्वराभ्यां नमो नमः। ओम लक्ष्मीनारायणाभ्यां नमो नमः। ओम सची पुरंदराभ्यां नमो नमः। ओम वाणी हिरण्यगर्भाभ्यां नमो नमः। ओम श्री राधा कृष्णाय नमो नमः। ओम श्री वित्तेश्वराय नमो नमः। ओम हनुमते नमो नमः। ओम धन धन्वंतरे नमो नमः। ॐ अन्नपूर्णादेव्यै नमो नमः। ॐ अन्नपूर्णादेव्यै नमो नमः। ॐ अन्नपूर्णादेव्यै नमो नमः। ॐ श्री दत्तात्रेयाय नमो नमः। ॐ श्री दत्तात्रेयाय नमो नमः। ॐ श्री दत्तात्रेयाय नमो नमः। ॐ सरस्वती महाभागे विद्ये कमललोचने विद्यारूपे विशालक्षि विद्यादेहि नमस्तुते। ॐ श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं महालक्ष्मी नमो नमः। ॐ सर्वमंगलमांगल्ये शिवे सर्वासाधिके शरण्यत्र्यम्बके गौरी नारायणी नमस्तुते। ॐ जयंती मंगला काली भद्रकाली कपालिनी दुर्गा क्षमा शिवा धात्री स्वसदा नमस्तुते। ॐ ब्रह्मा मुरारी त्रिपुरांतकारी भानु शशि भूमिसुतौ बुधस्य गुरु शुक्र शनि राहु केतवः सर्वे ग्रह शांतिकरा भवन्तु। गुरुर्ब्रह्मा गुरुर्विष्णु गुरुर्देवो महेश्वरा गुरुर्साक्षात् परब्रह्म तस्मै श्री गुरुवे नमः। ॐ सर्वे समुद्र सरिता तीर्थानि जलदानदायान्तु देवपूजार्थं दुरिताशयकारका। ॐ तुलसी माता नमो नमः। ॐ गंगा माता नमो नमः। ॐ नारद मुनिये नमो नमः। ॐ नमो बुद्धाय। ॐ नमो बुद्धाय। ॐ श्री वित्तेश्वराय नमो नमः। ॐ श्री वित्तेश्वराय नमो नमः। ॐ सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामया, सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःख भाग् भवेत्। ॐ बटुक भैरवाय नमो नमः। ॐ बटुक भैरवाय नमो नमः। ॐ बटुक भैरवाय नमो नमः। ॐ त्वमेव माता च पिता त्वमेव त्वमेव बन्धुश्च सखा त्वमेव त्वमेव विद्या द्रविणं त्वमेव त्वमेव सर्वं मम देव देव। ॐ कर्पूरगौरं करुणावतारं संसारसारं भुजगेन्द्रहारं सदा वसन्तं हृदयवृन्दे भवं भवानी सहितं नमामि। ॐ नीलाम्बुश्यामलकोमलाङ्ग सीता समारोपित वामभागं पाणौ महासायक चारुचापं नमामि रामं श्री रघुवंशनाथं। ॐ मूकं करोति वाचालं पङ्गुलङ्घयते गिरिं यत्कृपातमहं वन्दे परमानन्दमाधवं। कृष्णाय वासुदेवाय देवकीनन्दनाय च नन्दगोपकुमाराय गोविन्दाय नमो नमः। आकाशात् पतितं तोयं यथा गच्छति सागरं सर्वदेव नमस्कारे केशवं प्रति गच्छति, केशवं प्रति गच्छति। ॐ शांति शांति शांति। ओम।